देव्यै नमः। ब्रह्मलीन श्री स्वामी ओंकारानंदाय नमः। Today let us learn Bhagavad Gita chapter 3 Karma Yoga shloka number 16 to 20. Repeat after me. एवं प्रवर्तितं चक्रम् एवं प्रवर्तितं चक्रम् एवं प्रवर्तितं चक्रम् नानुवर्तयति हयः नानुवर्तयति हयः नानुवर्तयति हयः अघायुरिन्द्रियारामो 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 मोघं पार्थ स जीवति मोघं पार्थ स जीवति मोघं पार्थ स जीवति. Let us chant together. एवं प्रवर्तितं चक्रम् नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति. Now you chant. एवं प्रवर्तितं चक्रम् नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति. Listen to me. एवं प्रवर्तितं चक्रम् नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति. Repeat after me. Shloka number 17. यस्त्वात्मरतिरेव स्यात् यस्त्वात्मरतिरेव स्यात् यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मतृप्तश्च मानवः आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते तस्य कार्यं न विद्यते तस्य कार्यं न विद्यते. Let us chant together. यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते. Now you chant. यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते. Listen to me. यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते. Repeat after me. Shloka number 18. नैव तस्य कृतेनार्थो नैव तस्य कृतेनार्थो नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन नाकृतेनेह कश्चन नाकृतेनेह कश्चन न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः कश्चिदर्थव्यपाश्रयः कश्चिदर्थव्यपाश्रयः. Let us chant together. नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः. Now you chant. नैव तस्य कृतेनार्थो
नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः. Listen to me. नैव तस्य कृतेनार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः. Repeat after me. Shloka number 19. तस्मादसक्तः सततम् तस्मादसक्तः सततम् तस्मादसक्तः सततम् कार्यं कर्म समाचर कार्यं कर्म समाचर कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म असक्तो याचरन् कर्म असक्तो याचरन् कर्म परमाप्नोति पुरुषः परमाप्नोति पुरुषः परमाप्नोति पुरुषः. Let us chant together. तस्मादसक्तः सततम् कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः. Now you chant. तस्मादसक्तः सततम् कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः. Listen to me. तस्मादसक्तः सततम् कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः. Repeat after me. Last shloka of the day. Shloka number 20. कर्मणैव हि संसिद्धिम् कर्मणैव हि संसिद्धिम् कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः आस्थिता जनकादयः आस्थिता जनकादयः लोकसङ्ग्रहमेवापि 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 सम्पश्यन् कर्तुमर्हसि सम्पश्यन् कर्तुमर्हसि सम्पश्यन् कर्तुमर्हसि. Let us chant together. कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि. Now you chant. कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि. Listen to me. कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि. Now listen to all the 5 shlokas of the day. एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततम्
कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहमेवापि संपश्यन् कर्तुमर्हसि. O Arjuna, he who in this world does not follow the wheel of creation, thus set going in this world, does not perform his duties, leads a sinful and sensual life, and lives in vain. He who is content in the self only and derives happiness in the self alone and is content with the self has no duty. For him, there is no purpose in work done here, nor takes interest in work not done. Neither has he any self-interest nor depend on any being for his end. For this reason, perform the work that must be done always without attachment. If a man performs work free from attachment, he attains to the highest. Janaka and others attained perfection by work alone. Thus, regarding the maintenance of the world, you should work. हे अर्जुन, इस श्लोक में इस प्रकार प्रचलित सृष्टि चक्र के अनुसार नहीं चलता, वह इंद्रियों के द्वारा भोगों में रमण करने वाला पापमय जीवन बिताने वाला मनुष्य संसार में व्यर्थ ही जीता है। परंतु जो मनुष्य आत्मा में ही रमण करने वाला और आत्मा में ही तृप्त तथा आत्मा में ही संतुष्ट हो, उसके लिए कोई कर्तव्य नहीं है। उस कर्मयोग से सिद्ध महापुरुष का इस संसार में न तो कर्म करने से कोई प्रयोजन रहता है और न कर्म करने से ही कोई प्रयोजन रहता है, तथा संपूर्ण प्राणियों में किसी भी प्राणी के साथ इसका किंचित मात्र भी स्वार्थक संबंध नहीं रहता। इसलिए तू निरंतर आसक्ति रहित होकर सदा कर्तव्य कर्म को भली भांति करता रह, क्योंकि आसक्ति रहित होकर कर्म करता हुआ मनुष्य परमात्मा को प्राप्त हो जाता है। जनकादि ज्ञानी जन भी आसक्ति रहित कर्मों द्वारा ही परम सिद्धि को प्राप्त हुए। इसलिए लोक संग्रह को देखते हुए भी तू निष्काम भाव से कर्म करने के लिए योग्य है, अर्थात अवश्य करना चाहिए।